रामसमप्रभाम् मृगपतिस्कन्दस्थिताम् भीषणाम् कन्याभिकरवालखेटविलसत् हस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिखाम् चापम् गुणम् तर्जनीम् बिभ्राणाम् अनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। देवुवाच येभिस्तवैश्च माम् नित्यम् स्तोष्यते यः समाहितः तस्याहम् सकलाम् बाधाम् नाशयिष्यामि असंशयम्। मधुकैडभनाशम् च महिषासुरघातनम् चेतयिष्यन्ति ये तद्वत् वधम् शुम्भनिशुम्भयोः। अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषाम् दुष्कृतम् किञ्चित् दुष्कृतोऽथान चापदः भविष्यति न दारिद्र्यम् न चैवेष्टवियोजनम्। शत्रुतो न भयम् तस्य दस्युतो वानराजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च सदा भक्त्या परम् स्वस्त्ययनम् हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम। यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सरान तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम्। बलिप्रदाने पूजाया अग्निकार्ये महोत्सवे सर्वम् ममैतच्छरितम् उच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजाम् तथा कृताम् प्रतीक्षिष्याम्यकम् प्रीत्या वह्निहोमम् तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्ति समन्वितः। सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसारेण भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यम् तथा चोत्पत्तयः शुभाः पराक्रमम् च युद्धेषु जायते निर्भयः पुमान् त्रिपवत् संक्षयम् यान्ति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् माहात्म्यम् मम शृण्वताम्। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु
माहात्म्यं शृणुयान् मम उपसर्गाशमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नरैर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् सङ्घातभेदे च नृणाम् मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणाम् बलहानिकरम् परम् रक्षो भूतपिशाचानाम् पठनादेव नाशनम् सर्वम् ममैतन्माहात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्जदूपैश्च गन्धदीपैस्ततोत्तमैः विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैरसन्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत् सुचरिते श्रुते श्रुतम् हरति पापानि तथारोग्यम् प्रयच्छति रक्षाम् करोति भूतेभ्यो जन्मनाम् कीर्तनम् मम युद्धेषु चरितम् यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरि कृतम् भयम् पुंसाम् न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभामतिम् अरण्ये प्रान्तरेवापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिन्धव्याघ्रानुजातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वद्यो बन्ध्रदतोऽपि वा आघूर्णितो वा तेन स्थितः पोते महार्णवे स्वतत्सु चापि शास्त्रेषु सङ्ग्रामे भृजदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्जितोऽपि वा स्मरन् ममैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावा सिंहाद्या दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितम् मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिकाचण्डविक्रमा पश्यतामेव देवानाम् तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि
जगद्विध्वंसिनी तस्मिन् महोग्रे तुल विक्रमे निशुंभे च महावीर्ये शेषा पाताल माययुः एवं भगवती देवी सा नित्यापि पुनः पुनः संभूय कुरुते भूप जगत परिपालनम्। तन्मोक्ष्यते विश्वम् सैव विश्वम् प्रसूयते सायाचिता च विज्ञानम् तुष्टा ऋद्धिम् प्रयच्छति। व्याप्तम् तयैतत् सकलम् ब्रह्माण्डम् मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकाले ऋणाम् सैव लक्ष्मी वृद्धि प्रदा गृहे सैवाभावे सदा लक्ष्मी विनाशायोपजायते। स्तुता सम्पूजिता पुष्पैः धूपगन्धादिभिस्तथा ददाति वित्तम् पुत्रांश्च मतिम् कर्मे गतिम् शोभा।